नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। परम पूज्यानां प्रातस्मरणीयानां श्री गौरी केदारेश्वर स्वरूपाणां अस्मद् विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य अस्माकं सर्वेषां वन्दनीयानां स्वामी चरणानां पाद पद्मयोः सश्रद्धं प्रणम्य उपस्थितान् विदुषश्च प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। पूर्वेद्युः अस्माभिः विचारितम् आसीत् यत् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे अर्थवद ग्रहणस्य प्रयोजनं वर्तते न वा। सिद्धान्तिना उच्यते स्म अर्थवद ग्रहणस्य प्रयोजनमस्ति, तत्र च सिद्धान्तिना प्रतिपादितस्य प्रयोजनस्य खण्डनं पूर्वपक्षिणा कृतमासीत्। अन्ते च सिद्धान्तिना धनं वनम इत्यादौ प्रतिवर्णं प्रातिपदिक संज्ञा मा भूत् एतदर्थम् अर्थवद इति पदम् आवश्यकम्। तत् अन्यथा निराकर्तुं तस्य प्रतिवर्णम् अवयवस्य प्रतिवर्णं प्रातिपदिक संज्ञायाः व्यावृत्त्यर्थं पूर्वपक्षिणा अर्थवत् ग्रहणेनानर्थकस्य ग्रहणम् अस्याः परिभाषायाः आश्रयणं कृतमासीत्। तदपि सिद्धान्तिना निरस्तं, यतोहि विशिष्ट रूपोपादान विषया इयं परिभाषा वर्तते। अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे कस्यचिदपि कस्यचिदपि विशिष्ट रूपोपादानस्य असत्वात् अत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिः अत्र भवितुं नार्हति। तस्मात्
अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञा स्यादेव तद्व्यावृत्त्यर्थम अर्थवत् पदम आवश्यकम। एतावत् पर्यन्तं पूर्वेद्युः अस्माभिः विचारितम् आसीत्। अत्र भवताम् एका शंका स्यात् यत् प्रौढमनोरमायां तत्त्वबोधिनी टीकायां महाभाष्ये च प्रथमतया अर्थवद् इति पदस्य उपादानाभावे वनं धनम् इत्यादौ अनर्थकस्य प्रत्येकं वर्णस्य प्रातिपदिक संज्ञा स्यात् इति दोषः दत्तः। तर्हि अनर्थकाः वर्णाः प्रातिपदिकावयवाः अपि वर्तन्ते, एवंच धात्वयवाः अपि वर्तन्ते, प्रत्ययावयवाः अपि वर्तन्ते। यथा वन इत्यत्र व अ न अ इति समुदाय एव अर्थवान् अस्ति, तस्य एकदेशः अनर्थकः। तर्हि इदानीं पर्यन्तं सिद्धान्तिनान्वये अनर्थकस्य प्रातिपदिकावयवस्य प्रातिपदिक संज्ञा मा भूत्, एतदर्थमेव अर्थवत् इति पदं सूत्रे उपात्तं वर्तते इति अस्माभिः निश्चितं वर्तते, अवगतं च वर्तते। तर्हि भवतां शंका स्यात् यत् यथा प्रातिपदिकावयवस्य अनर्थकस्य प्रातिपदिक संज्ञायाः व्यावृत्तिः अर्थवत् पदस्य प्रयोजनं वर्तते, तद्वत् धात्वयवस्य प्रत्ययावयवस्य प्रत्ययान्त तदाद्यवयवस्य अनर्थकस्य प्रातिपदिक संज्ञायाः व्यावृत्तिः अर्थवत् पदस्य प्रयोजनं भवितुम् अर्हति न वा इति नूनमेव शंका स्यात्। यतो हि टीका ग्रंथेषु तु वनं धनम् इत्यादौ प्रतिवर्णं प्रातिपदिक संज्ञा मा भूत्, एतदर्थम् अर्थवद् इति पदम् आवश्यकम्। पुनश्च तत् प्रयोजनं नास्ति, तर्हि अर्थवत् पदस्य भाष्योक्तं प्रयोजनं दास्यते इति अनुपदमेव अस्माभिः विचारयिष्यते। किन्तु यथा अर्थवत् इति पदस्य उपादानाभावे वनं धनम् इत्यादौ प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः तद्वत् पचति। इत्यत्र प्रत्येकं प्रातिपदिक संज्ञायाः आपत्तिः अस्ति न वा। मतुप् इत्यत्र मत् इति अवशिष्टं भवति, तर्हि तत्र प्रत्येकं प्रत्ययावयवस्य प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः वर्तते न वा। यदि वर्तते तर्हि धनं वनम् इत्युपलक्षणमस्ति इति वक्तव्यम्। न वर्तते चेत् किमर्थं न वर्तते इति उपपादनीयं भवति। राहुल महोदयः। हाँ महोदय।
अवगम्यते मया किमुच्यते? आम् आम् अवगम्यते। मतुप् उत्तम इत्यत्र जी, मत् हाँ हाँ, वदन्तु वदन्तु। मतुप् इति प्रत्यये मत् इति अवशिष्यते, तस्य प्रत्येकस्य अवयवस्य प्रातिपदिकसंज्ञा भवति न वा? भवति चेत् धनं वर्णम् इत्यत्रापि प्राप्नोति, न भवति चेत् कथं न भवति इति संशयः। इति निरूपणीयं, यतोहि हाँ हाँ प्रौढमनोरमायां तत्त्वबोधिनी टीकायां साक्षात् महाभाष्ये च अर्थवदिति किम धनं वनम् इत्यादौ प्रतिवर्णं प्रातिपदिक संज्ञा मा भूत् इत्युक्तम्। तर्हि अत्र अयं संशयः यत् अर्थवद् इति पदस्याभावे प्रातिपदिकाव्यवस्य अनर्थकस्य वर्णस्यैव प्रातिपदिक संज्ञायाः आपत्तिः वर्तते, अथवा धात्वव्यवस्य अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञायाः आपत्ति। प्रत्ययाव्यवस्य अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञायाः आपत्ति। प्रत्ययान्त तदाद्यव्यवस्य अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः। यदि आपत्तिः अत्रापि संभवति चेत् महाभाष्ये धनं वनम् इत्यादौ प्रातिपदिक संज्ञा मा भूत् इति वाक्ये धनं वनम् इति उपलक्षणं वर्तते धातोः प्रत्ययस्य प्रत्ययान्त तदादेश्च इति वक्तव्यम्। उपलक्षणं नास्ति तर्हि धात्वव्यवस्य अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञा किमर्थं न भवति इति वक्तव्यं खलु। यतोहि पच् डुपचस् पाके, तर्हि क्रिया पाक क्रियावाचकत्वं पच् प अ च इति समुदाये वर्तते, अथवा प्रत्येकं वर्णे पाक क्रियावाचकत्वम् अस्ति। पकारे अकारे चकारे वा क्रियावाचकत्वं कुत्र अस्ति? पच् समुदाये। इति समुदाये एव अस्ति। तर्हि पच् अयं समुदायः एव अर्थवान् अस्ति, तस्य एकदेशः पकारः अकारः चकारः अनर्थकः वर्णः अस्ति न वा? अस्ति। हाँ, साधु अस्ति। तर्हि अधुना अर्थवद् इति पदं न दीयते चेत् पच् धात्वव्यवः पकारः धातु भिन्नः वर्तते, यतोहि पकारस्य धातु संज्ञा न भवति। कथं? भ्वादिगण पठितत्वे सति क्रियावाचकत्वं धातुत्वं, तर्हि पकारः क्रियावाचकः न वर्तते, अतः तस्य न धातु संज्ञा इति भवद्भिरेव उक्तं। पच इत्यस्यैव क्रियावाचकत्वं वर्तते, केवलं पकारस्य क्रियावाचकत्वं नास्ति, अतः पकारस्य धातुत्वं न वर्तते, तस्मात् पकारः धातु भिन्नः। पकारः यतः धात्वव्यवः अतः स न प्रत्ययः, तस्मात् प्रत्यय भिन्नोऽपि अस्ति। प्रत्ययान्त तदादि भिन्नः अपि वर्तते। अधुना अर्थवद् इति पदं तु नास्ति, तर्हि पच धात्वव्यवस्य पकारस्य धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् प्रत्ययान्त तदादि भिन्नत्वात् प्रातिपदिक संज्ञा स्यात्। आनर्थक्यं तु उभयत्रापि समानमेव वर्तते। यथा प्रातिपदिकावयवे प्रत्येकं वर्णे आनर्थक्यमस्ति, तद्वत् धात्वव्यवे पच इत्यादौ पकारे आनर्थक्यं समानम्। एवमेव प्रत्ययावयवे मतुप्, अत्र मतुप् प्रत्यय एव अर्थवान् अस्ति, तस्य एकदेशः मकारः अकारः तकारो वा अर्थवान् नास्ति।
न वा स प्रत्ययः यतोहि अर्थबोधकत्वमेव प्रत्ययत्वं प्रत्ययाधिकार पठितत्वे सति स्वार्थ स्वप्रकृत्यर्थान्यतरार्थ बोधकत्वमेव प्रत्ययत्वम् मतुप घटक मकारः कंचन अपि अर्थं न बोधयति अतः स न प्रत्ययः तर्हि तत्रापि अनर्थक्यं तदवस्थम् एवंच मतुप घटक मकारः तकारो वा धातु भिन्नः प्रत्यय भिन्नः प्रत्ययान्त तदादि भिन्नः वर्तते अतः तस्यापि प्रातिपदिक संज्ञा प्राप्नोति तर्हि अयं संशयः अस्ति नमस्ते यत् महोदय धातुः प्रातिपदिकत्व पर्युदासः इति उच्यते चेत् सुतरामेव धातु अवयवानां पर्युदासः उच्यते खलु वक्तुं शक्यते अधुना पश्यन्तु धातु पर्युदासः अस्ति चेत् धातु पर्युदासेन कः अर्थः लभ्यते धातु भिन्नं प्रातिपदिकं भवति अयमेव अर्थः खलु उत्तम जी तर्हि श्रूयते महोदय पच घटक पकारः धातु भिन्नः अस्ति न वा उत्तम जी अस्ति महोदय उत्तम महोदयः न श्रूयन्ते अस्ति सत्यं भवद्भिः साधु उक्तम् अस्ति कथम अस्ति इति प्रतिपादयामि यतोहि पच क्रियावाचकः वर्तते पकारः क्रियावाचकः नास्ति इति भवद्भिरेव निर्णीतं खलु अतः पच धातुः तस्मात् भिन्नः वर्तते पकारः भेद नियामकः कः तर्हि क्रियावाचकत्व रूप धर्म एव भेद नियामकः घटः पटात् भिद्यते किमर्थं भिद्यते यतोहि घटे घटत्वम् अस्ति तच्च घटत्वं पटे न वर्तते अतः घटः पटात् भिद्यते तर्हि पच इत्यत्र क्रियावाचकत्वम् अस्ति पकारे क्रियावाचकत्वं न वर्तते अतः पच एव धातुः पकारः धातु नास्ति तस्मात् धातु भिन्नः एवमेव मतुप इत्यत्र मकारः न प्रत्ययः प्रत्ययः इत्युक्ते यः प्रत्ययाधिकारे पठितः वर्तते अथ च स्वप्रकृत्यर्थस्य अर्थं बोधयति अथवा स्वार्थं बोधयति स एव प्रत्ययः भवति तद् भवद्भिः लघु शब्देन्दु शेखरे पठितं स्यात् प्रत्ययाधिकार पठितत्वे सति स्वप्रकृत्यर्थ स्वार्थान्यतरार्थ बोधकत्वं प्रत्ययत्वम् तर्हि मतुप घटक मकारः अकारः तकारो वा न तु स्वप्रकृतेः अर्थं बोधयति न वा स्वार्थं बोधयति अतः स न प्रत्ययः एवंच मत इत्यत्र अर्थबोधकत्व रूपः धर्मः वर्तते तद अवयवे तकारे मकारे अकारे वा अर्थबोधकत्व रूपो धर्मः नास्ति तस्मात् मत इति प्रत्ययात् प्रत्ययावयवः भिद्यते भेदः अस्ति अतएव प्रत्ययावयवः इति समुदाय ग्रहणेन अवयवानां ग्रहणं न भवति वा समुदाय ग्रहणेन अवयवानां ग्रहणं नैव अत्र भवति यतोहि समुदाये अर्थवाचकत्व रूपः धर्मः अस्ति अवयवे अर्थवाचकत्व रूपः धर्मः न वर्तते यथा एवं यदि लोके उच्यते रामः नागच्छेत् इति रामस्य पर्युदासः तर्हि रामगत अवयवानामपि पर्युदासः भवति तद्वत् धातोः पर्युदासः तर्हि धातु अवयवानामपि प्रातिपदिकत्व पर्युदासः इति वक्तुं शक्यते न रामः नागच्छति इत्युक्ते अधुना पश्यन्तु रामः नागच्छति इत्युच्यमाने अत्र कस्य निषेधः भवति अवयविनः
न न आगमन रामस्य क्रियायाः न रामस्य न निषेधः अपितु रामकर्तृक गमनस्य निषेधः। आम् रामः नागच्छति इत्युक्ते रामस्य न निषेधः अपितु रामस्य यदि निषेधः स्यात् तर्हि रामस्तु वर्तमानः वर्तते। उत्तम महोदयः कलकत्तायाम् आसीनः त्रिपुरायां नागच्छति, तर्हि त्रिपुरायां नागच्छति इत्युक्ते कस्य निषेधः? न उत्तम महोदयस्य निषेधः अपितु उत्तम महोदय कर्तृक आगमनस्य निषेधः। तर्हि रामः नागच्छति इत्युक्ते न अनेन वाक्येन रामस्य निषेधः क्रियते अपितु रामकर्तृक गमनस्य निषेधः। अत्र अत्र धातु पर्युदासः वर्तते, तेन धातु भिन्नं प्रातिपदिकं भवति, अयम् अर्थः लभ्यते। अधुना पश्यामः धातु प्रतियोगिक भेदः तद अवयवे अस्ति न वा? तर्हि सुतराम् अस्ति, यतोहि पच धातुः वर्तते, तद् भेदः तद अवयव पकारे वर्तते। अधुना इदं ज्ञातव्यं यत् भेदः कुत्र भवति? भेद प्रतियोगी वृत्ति यह धर्मः स धर्मः यदि क्वचित् न भवति तर्हि तदा तस्य भेदः। पश्यन्तु, घट भेदः पटे वर्तते। कथं? घट भेदस्य प्रतियोगी अस्ति घटः, तद वृत्ति धर्मः घटत्वं, तच्च घटत्वं पटे नास्ति, अतएव पटे घट भेदः। घटे घट भेदः नास्ति। कथं? घट भेदस्य प्रतियोगी घटः, तद वृत्ति घटत्वं, तच्च घटत्वं घटे अस्ति, अतएव घटम उद्दिश्य घट भेदः न विधीयते। यतोहि घटे घट भेदः स्थातुं नैव शक्नोति। तर्हि पच धातु भेदः तद अवयवे पकारादौ अस्ति। यतोहि पच धातु अस्ति, तस्य धातु प्रतियोगिक भेदस्य अनियोगी अवयवः भवति। यतोहि धातुः इत्युक्ते क्रियावाचकः धातुः, भ्वादिगण पठितत्वे सति क्रियावाचकत्वं धातुत्वं। तर्हि पच इत्यत्र भ्वादिगण पठितत्वे सति क्रियावाचकत्व रूपः धर्मः अस्ति, परं तद अवयवे पकारादौ भ्वादिगण पठितत्व विशिष्ट क्रियावाचकत्व रूपः धर्मः नास्ति। अतः अत्र भेदः वक्तुं शक्यते। एवमेव प्रत्ययावयवे, एवमेव प्रत्ययान्तावयवे। तर्हि इदं व्यावर्त्यम् अर्थवत् पदस्य भवितुमर्हति न वा इति प्रश्नः। यदि उच्येत यत् धात्ववयवस्य प्रातिपदिक संज्ञा वारणार्थं धातु पदस्य धात्ववयवे लक्षणा करिष्यते, प्रत्यय पदस्य प्रत्ययावयवे लक्षणा करिष्यते, प्रत्ययान्त तदादि पदस्य प्रत्ययान्त तदाद्यवयवे लक्षणा करिष्यते। तदा अधुना सूत्रार्थः भविष्यति धात्ववयव भिन्नं प्रत्ययावयव भिन्नं प्रत्ययान्त तदाद्यवयव भिन्नं प्रातिपदिकं भवति। अर्थवत् इति पदं नास्ति। तथा च पच्यति इत्यादौ धात्ववयवस्य प्रत्ययावयवस्य च प्रातिपदिक संज्ञायाः वारणं कर्तुं शक्यते। मतुप् इत्यत्रापि प्रत्ययावयवस्य प्रातिपदिक संज्ञायाः शक्यते।
उपगु ङस् अण् इत्यत्र प्रत्ययान्त तदाद्यवयवस्य उकारादेश्च अनर्थकस्य प्रातिपदिक संज्ञायाः वारणं कर्तुं शक्यते, किन्तु धातोः प्रत्ययस्य च प्रातिपदिक संज्ञायाः आपत्ति स्यात्। यतोहि अधुना धातुपदस्य धात्ववयवे लक्षणा कृता एवंच धात्ववयव भिन्नं प्रातिपदिकं भवति। तर्हि पच इत्यत्र धात्ववयवः वर्तते, पकारः अकारः चकारः, तद् भिन्नः वर्तते पच इति समुदायः। यतोहि अवयव भेदः समुदाये अस्ति। पच धात्ववयव भेदः पच इति समुदाये वर्तते। तर्हि अधुना समुदायस्य धातोः प्रातिपदिकत्वापत्तिः, एवमेव प्रत्ययस्यापि प्रातिपदिकत्वापत्तिः। तर्हि इदानीम् उभयस्मिन् अपि पक्षे दोषः आगतः। यदि धातुपदस्य लक्षणा न क्रियते तदा धात्ववयवस्य प्रातिपदिकत्वापत्तिः, धातुपदस्य धात्ववयवे लक्षणा क्रियते तदा धातोः एव प्रातिपदिकत्वापत्तिः। तर्हि अत्र किं कर्तव्यं? तर्हि उच्यते धातुपदस्य धात्ववयवे एव लक्षणा स्वीक्रियताम्, प्रत्ययपदस्य प्रत्ययावयवे एव लक्षणा स्वीक्रियताम्। तर्हि धातोः प्रत्ययस्य च प्रातिपदिक संज्ञा प्राप्नोति, तस्य वारणं कथं कर्तव्यं? तर्हि उच्यते तस्य वारणं महाभाष्यकारकृत नियम प्रदर्शनेन धातोः प्रत्ययस्य च प्रातिपदिक संज्ञायाः वारणं कर्तुं शक्यते। भाष्यकारैः कथं नियमः कृतः? तर्हि भाष्ये अधातु पर्युदासः, अधातुरिति पर्युदासः, प्रत्यय इति पर्युदासः मास्तु। तर्हि भाष्यकारैः उक्तं धातु पर्युदासाभावे प्रत्यय पर्युदासाभावे धातु प्रत्यययोः प्रातिपदिक संज्ञा स्यात्। तर्हि भाष्यकारैः उक्तं यत् कृत् तद्धित ग्रहणं नियमार्थं भविष्यति। यदि धातोः प्रातिपदिक संज्ञा स्यात् तर्हि कृदन्तस्यैव। तर्हि इदानीं कृदन्तस्य धातोः एव प्रातिपदिक संज्ञा भविष्यति, न तु शुद्धस्य धातोः न वा तिङन्तस्य। अतः तेन धातोः प्रातिपदिक संज्ञायाः व्यावृत्तिः कर्तुं शक्यते। एवमेव यदि प्रत्ययान्तस्य प्रातिपदिक संज्ञा स्यात् तर्हि तद्धितान्तस्यैव। तर्हि अन्य प्रत्ययान्तस्य तिङन्तस्य प्रातिपदिक संज्ञायाः व्यावृत्ति भाष्यकारकृत नियम प्रदर्शनेनैव कर्तुं शक्यते। अतः धात्ववयवस्य प्रातिपदिक संज्ञायाः प्राप्तिः भाष्यकारैः नोक्ता। केवलं वनं धनम् इत्यत्रैव प्रातिपदिक संज्ञायाः धनं वनम् इत्यादौ प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः उक्ता वर्तते। द्वितीयः विचारः यत् यदा महाभाष्ये अर्थवत् इति किं तर्हि वनं धनम् इति भाष्यकारैः उक्तं। तर्हि प्रथमतया वन शब्दस्य उपादानं, द्वितीयतया धन शब्दस्य उपादानं।
तर्हि प्रथमतया वन शब्दस्य उपादाने भाष्यकारस्य किंचित स्वारस्यम् अस्ति वा इति चिन्तनीय। तर्हि उच्यते, अस्माभिः उच्यते अस्ति स्वारस्यम्। कथं? यदा धातुपदस्य धात्वव्यवे लक्षणा, प्रत्ययपदस्य प्रत्ययावयवे लक्षणा, तदा धनम इत्यादौ प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः न संभवति। यतो हि धिनोतेर्धनम्, अत्र धन शब्दः व्युत्पन्नः वर्तते। एवंच अत्र कश्चन प्रत्ययः कल्पनीयः, कश्चन धातुः कल्पनीयः, तथा च धन इत्यत्र ये अनर्थकाः वर्णाः वर्तन्ते ते धातोः अवयवाः भविष्यन्ति अथवा प्रत्ययावयवाः भविष्यन्ति। तर्हि यदा धातुपदस्य धात्वव्यवे लक्षणा, प्रत्ययपदस्य प्रत्ययावयवे लक्षणा, तदा धन इत्यत्र धकारादेः अनर्थकस्य वर्णस्य अर्थवत् इति पदस्य अभावेपि प्रातिपदिक संज्ञायाः प्राप्तिः न वक्तुं शक्यते। किंतु वन शब्दस्तु सर्वथा अव्युत्पन्नं प्रातिपदिकं वर्तते। अत्र प्रकृति प्रत्यय विभागः कर्तुं न शक्यते। एवंच अर्थवत् इति पदस्य अभावे वन शब्दावयवस्य अनर्थकस्य प्रातिपदिक संज्ञायाः आपत्तिः अस्ति। अतएव भाष्यकारैः अर्थवत् इति पदस्य व्यावृत्ति प्रदर्शनावसरे प्रथमतया वन शब्दस्य उपादानं कृतम्। एवंच यदि वन शब्दे प्रत्येकं वर्णस्य प्रातिपदिक संज्ञा स्यात्, तथा च स्वादित्पत्तिः स्यात्, एवंच वकारस्य लोपो व्योर्वलि इति सूत्रेण लोपः, नकारस्य न लोपः प्रातिपदिकान्तस्य इति सूत्रेण लोपापत्तिश्च स्यात्, तदर्थम् अर्थवद् इति पदस्योपादानं कर्तव्यम्। अत्र पूर्वतनं व्याख्यानम् आश्रित्य भवतां प्रश्नः स्यात् यत् अव्युत्पत्ति पक्षे वन इत्यादौ प्रत्येकं वर्णेभ्यः स्वाद्युत्पत्तिः कथं संभवति? यतो हि पूर्वतने व्याख्याने एकवचनम् उत्सर्गतः करिष्यते इति भाष्यमपि सति गमके एव प्रवर्तते। तर्हि अत्रापि प्रत्येकं वर्णेभ्यः स्वाद्युत्पत्ति स्वीकारार्थं किंचित गमकं न वर्तते। अतः अत्र स्वाद्युत्पत्तिः न संभवति, फलाभावात् प्रातिपदिक संज्ञापि न संभवति। अत्र आवान्तर प्रश्नः भवितुमर्हति यत् अस्तु अधुना प्रातिपदिक प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायां गमकस्य अभावात् स्वाद्युत्पत्तिः न भवति इति चेत् सत्यं, किन्तु प्रातिपदिक संज्ञायाः अन्यदपि प्रयोजनमस्ति खलु। प्रातिपदिकात् धात्वर्थे णिच्। तर्हि यदि प्रातिपदिकं ब इति प्रातिपदिकं वर्तते, अ इति प्रातिपदिकम् अस्ति, न इति प्रातिपदिकं वर्तते, तर्हि तस्मात् प्रातिपदिकात् धात्वर्थे णिच् स्यात्। एवंच तस्य धातु संज्ञायां ततः लडादयः स्युः, तर्हि उच्यते अत्र णिच् प्रत्ययः अपि कर्तुं न शक्यते। यतो हि
तत्करोति तदाचष्टे। अत्र करोत्यर्थे णिच् प्रत्ययः कदा भवति? तदाचष्टे। तदाचष्टे इत्यनेन करण कर्म रूप यत्र करण रूपम कर्म रूपम वा साधनं भवति तदा एव तत्करोति तदाचष्टे इत्यनेन शास्त्रेण करोत्यर्थे प्रातिपदिकात् णिच् प्रत्ययः। किंतु अत्र प्रकृतस्थले वकारादौ तथा विवक्षा कर्तुं न शक्यते, असंभवात्। अतः प्रातिपदिक संज्ञा निमित्तक णिच् प्रत्ययः अपि भवितुं नार्हति। तस्मात् धनं वनम् इत्यादौ फलाभावात् प्रातिपदिक संज्ञायाः प्राप्तिः न वर्तते। तर्हि अर्थवत् इति पदस्योपादानं किमर्थम् इति चेत् दश दाडिमानि षडपूपाः, दश दाडिमानि षडपूपाः इति अनर्थक समुदायस्य प्रातिपदिक संज्ञा व्यावृत्त्यर्थम् सूत्रे अर्थवत् इति पदम् आवश्यकम्। इदानीं दश दाडिमानि षडपूपाः इति वाक्यं सार्थकं न वर्तते। वाक्यं कदा सार्थकं भवति, कदा निरर्थकं भवति चेत् यदा परस्परान्वयार्थ बोधकं वाक्यं भवति तदा तद वाक्यं सार्थकम्। इत्युक्ते वाक्य घटक पदानां यदा परस्परम् आकांक्षा भवति तदा अन्वयः, यदा आकांक्षा न भवति तदा न अन्वयः। तर्हि अत्र परस्परान्वयार्थ, अन्वय इत्युक्ते संबंध, परस्पर संबंधार्थ बोधकं वाक्यमेव अर्थवत् भवति। परस्पर संबंधार्थाबोधकं वाक्यं तु न अर्थवत्। यथा अत्र रामः गच्छति इति वाक्यम् अहं वदामि, तदा इदं वाक्यम् अर्थवत् वर्तते। यतोहि गच्छति इति क्रिया वर्तते, अत्र च साध्या क्रिया, साध्यस्य साधनाकांक्षा वर्तते, साधनस्य च साध्याकांक्षा अस्ति। अतः परस्पर आकांक्षायाः सत्वात् रामपदार्थस्य गमनक्रियायां कर्तृता संबंधेन अन्वयः भवति। यदा रामः, दण्डः, तडागः, पुरुषः, यन्त्रम् एतावन्ति पदानि मया उक्तानि, एतादृश पद समुदायः अर्थवान् न वर्तते। यतोहि रामः, तडागः, अत्र राम पदार्थस्य तडाग पदार्थेन साकम् आकांक्षा एव नास्ति। कश्चन पुरुषः एवं वदति रामः पुस्तकं, तडागः यन्त्रं, तदा भवतां वाक्यार्थबोधो न जायते। किं वदति? केवलं पदानि उच्चारयति, तत्र संबंधः नैव वर्तते इति अस्माभिः उच्यते। कथं? यतोहि एतादृश पद समुदायः
अनर्थकः वर्तते परस्परान्वयार्थ अबोधकत्वात् तद्वदेव दश दाडिमानि षडपूपाः। अस्य वाक्यस्य अर्थः भवद्भिः ज्ञायते? दश दाडिमानि षडपूपाः वाक्यार्थः ज्ञायते? आं महोदय। दश राहुल जी? दाडिमफलानि हाँ पुनः अपूपः नाम केक् इत्युच्यते। हाँ सत्यं सत्यं। तद् दाडिमफल फलम् इत्युक्ते तत् अनार, 10 अनार, 6 अपूप। डालिम इति उच्यते। डालिम बङ्गभाषायां। डालिम। हाँ तर्हि 10 डालिम, 6 अपूप। केक भवतु, ब्रेड वा भवतु, तत् स्वस्व क्षेत्रीय भाषायां तस्य संज्ञा पृथक् पृथक् वर्तते। तर्हि अत्र पोए पुआ पोए, पुआ हाँ हाँ पुआ, सत्यं सत्यं पुआ। वो विशेष पर्वणि घृतेन, उष्ण घृतेन अथवा तत् किं भवति, रिफाइन, तेन वा संभार्ज्य यदा निष्कास्यते तदा तत् अपूप इति कथ्यते, पुआ। पिष्टकस्यैव तत् निर्मीयते। प्रायः बंगदेशे, उत्कल प्रदेशे, बिहार प्रदेशे वा भवति अपूप इति पुआ। तर्हि 10 दाडिमानि षडपूपाः। 10 अनार है, 6 पुए हैं। अधुना 10 दाडिमानि इत्यस्य षडपूपाः इत्यनेन साकम् आकांक्षा एव न वर्तते। अतः उभयोः निरकांक्षत्वात् उभयोः अन्वयः न जातः। तर्हि इदं परस्परान्वयार्थाबोधकं, परस्परान्वयार्थस्य अबोधकं वाक्यं भवति। अतः इदं वाक्यं न अर्थवत्। अधुना अर्थवत् इति पदस्य अभावे 10 दाडिमानि षडपूपाः इति निरर्थक समुदायस्य प्रातिपदिक संज्ञा स्यात्। यतोहि अयं समुदायः धातु भिन्नः, प्रत्यय भिन्नः, प्रत्ययान्त तदादि भिन्नः वर्तते। अतः तस्य प्रातिपदिक संज्ञा स्यात्। सत्यां हि प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः लुक् स्यात्। अतः अनर्थक समुदायस्य प्रातिपदिक संज्ञा व्यावृत्त्यर्थम अर्थवत् इति सूत्रे अर्थवत् इति पदं देयम् इति भाष्यकारैः सिद्धान्तितम्। एवञ्च अन्तो गत्वा अर्थवत् सूत्रे अर्थवत् पदस्य प्रयोजनं वर्तते 10 दाडिमानि षडपूपाः इति अनर्थक समुदायस्य प्रातिपदिक संज्ञायाः व्यावृत्तिः। तदर्थम् अर्थवद् इति पदं दातव्यम्। इदानीं भवतां प्रश्नः स्यात् यत् समास ग्रहणकृत नियमेन व्यावृत्तिः भवितुमर्हति वा? यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव। 10 दाडिमानि षडपूपाः इति समासस्तु नास्ति, इदं वाक्यं वर्तते। अतः समास ग्रहणकृत नियमेन तस्य व्यावृत्तिः स्यात्। तर्हि व्यावृत्तिः वक्तुं न शक्यते, यतोहि भाष्यकारैः अर्थवत् समुदायानां समास ग्रहणं नियमार्थम् इत्युक्तम्। अर्थवत् समुदाय इत्यत्र तन्त्रं वर्तते, तेन द्विविधः अर्थः, तस्य विग्रहः द्विविधः भवति। अर्थवतां समुदायः, अर्थवत् समुदायः, अर्थवांश्चासौ समुदायः, अर्थवत् समुदायः। एवञ्च
अर्थवतां समुदायः यः अर्थवांश्च यः समुदायः तस्यैव समुदायस्य समास ग्रहणकृत नियमेन व्यावृत्तिः। यथा रामो गच्छति इति वाक्यस्य समास ग्रहणकृत नियमेन व्यावृत्तिः। अत्र राम इति अर्थवान् वर्तते, गच्छति इति अर्थवान् अस्ति, एवञ्च अर्थवतोः अयं समुदायः। एवञ्च इदं वाक्यं परस्परान्वयार्थबोधकं भवति इति कृत्वा अर्थवान् अपि वर्तते। एवञ्च अर्थवतोः समुदायः अस्ति, अर्थवांश्च वर्तते, तस्मात् समास ग्रहणकृत नियमेन रामो गच्छति इति वाक्यस्य व्यावृत्तिः। अत्र अर्थवतां समुदायः दश दाडिमानि षडपूपाः। अत्र दश इत्यपि अर्थवान् अस्ति, दाडिमानि इत्यपि अर्थवान् वर्तते, षड इत्यपि अर्थवान् अस्ति, अपूपाः इत्यपि अर्थवान् अस्ति। अतः दश अर्थवतां समुदायस्तु अस्ति, किन्तु अर्थवान् समुदायः न वर्तते इति कृत्वा समास ग्रहणकृत नियमेन तस्य व्यावृत्तिः वक्तुं न शक्यते। अतः अर्थवत् इति पदस्य उपादानाभावे दश दाडिमानि षडपूपाः इत्यत्र प्रातिपदिक संज्ञा स्यात्। तद् व्यावृत्त्यर्थम् अर्थवत् इति पदस्योपादानं कर्तव्यम् इति सिद्धान्तः। इदानीम् एकं बोधनीयम् अस्ति यत् एकवचनम् उत्सर्गतः करिष्यते इति भाष्यवचनेन एकवचन संज्ञकः प्रत्ययः सति गमके एव प्रवर्तते इति पूर्वम् अस्माभिः उक्तमासीत्, ग्रन्थेपि तथा उक्तमस्ति। किन्तु सति गमके एव प्रवर्तते इत्यत्र किं प्रमाणम्? एकवचनम् उत्सर्गतः सति गमके एव इत्यत्र किं प्रमाणम्? तर्हि उच्यते अत्र भाष्यम् एव प्रमाणं वर्तते। अर्थवत् सूत्रस्य भाष्यम् एवञ्च ज्ञाप्रातिपदिकात् इति सूत्रस्य भाष्यम्। अत्र भाष्यमेव प्रमाणं वर्तते, सति गमके एव एकवचनम्, गमकाभावे एकवचनं न भवति। कथं? तर्हि अर्थवत् सूत्रे भगवता भाष्यकृता विचारितं यत् निपातस्य अनर्थकस्य प्रातिपदिक संज्ञा वक्तव्या। अनर्थकस्य निपातस्य प्रातिपदिक संज्ञा वक्तव्या। खंजति निखंजति, लभ्यते प्रलभ्यते इति अनर्थकस्य निपातस्य प्रातिपदिक संज्ञा वक्तव्या। तर्हि पूर्वपक्षिणा पृष्टं किमर्थं प्रातिपदिक संज्ञा वक्तव्या? तर्हि भाष्ये उक्तं यत् स्वाद्युत्पत्त्यर्थं प्रातिपदिक संज्ञा वक्तव्या। तदनन्तरं भाष्ये उक्तं यत् प्रातिपदिक संज्ञायामेव स्वादयः न प्रतिबद्धाः। प्रातिपदिक संज्ञायां सत्यां स्वादयः भवन्ति इति न नियमः, अपितु एकवचनाद्यर्थेषु स्वादयः विधीयन्ते। अत्र एकत्वादि रूपस्य अर्थस्य प्रतीत्यभावात् सत्यामपि प्रातिपदिक संज्ञायां स्वादयः न प्राप्नुवन्ति। तर्हि एकवचनम् उत्सर्गतः करिष्यते इति भाष्ये उक्तम्। अत्र एकवचनम् उत्सर्गतः करिष्यते,
तर्हि एकवचन इति महासंज्ञाकरणमस्ति। तर्हि एकत्वम् उच्यते अनेन तत् एकवचनम्। एकत्वम् उच्यते अनेन तत् एकवचनम्। तर्हि अत्र एकवचन संज्ञक प्रत्ययेन किमगत एकत्वम् उच्यते? अत्र तु सर्वथा खञ्जति निखञ्जति इति निपातः अनर्थकः अस्ति। अतः तत्र संख्या लिंगादेः प्रतीत्यभावात् तद्गतम् एकत्वं प्रत्ययेन वक्तुं न शक्यते। तर्हि भाष्ये अव्ययादाप् सुपः इति गमकात् अत्र औत्सर्गिकम् एकवचनम्। अनेन भाष्येन इदं ज्ञायते यत् गमके सत्येव एकवचनमपि उत्पद्यते इति एकम्। द्वितीयम् ज्ञाप्रातिपदिकात् इति सूत्रस्थं भाष्यं प्रमाणम्। कथं? तत्र ज्ञाप्रातिपदिकात् इत्यस्य अधिकाराभावे तिङन्तेभ्यः स्वादित्पत्तिम् आशंक्य भगवता भाष्यकृता समाधानं दत्तं यत् पचति इत्यादौ एकत्वस्य उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन पुनः एकत्वरूपार्थबोधनाय सुप्रत्ययः न स्यात्। यदि गमका भावेपि उत्सर्गतः एकवचन संज्ञकः प्रत्ययः सर्वत्र स्यात्, तर्हि अत्रापि तिङन्तस्थले एकत्व द्वित्वादि संख्यायाः प्रतीत्यभावेपि उत्सर्गतः एकवचनं स्यादेव। तर्हि भाष्यकारस्य एकत्वस्य उक्तत्वात् न सु उक्तार्थानाम् अप्रयोगात् इति न्यायेन प्रदत्तं समाधानम् अनर्थकं स्यात्। तदेव बोधयति यत् सति गमके एव एकवचनम् उत्सर्गतः प्रवर्तते, गमकाभावे एकवचनम् उत्सर्गतः न प्रवर्तते। अस्तु, एतावत् पर्यन्तम् अर्थवत् पदस्य दश दाडिमानि षडपूपाः इति निरर्थक समुदायस्य प्रातिपदिक संज्ञायाः व्यावृत्ति रूपं प्रयोजनं लब्धम्। तदुपरि पूर्वपक्षी वदति यत् सत्यम् अर्थवत् इत्यस्य इदं प्रयोजनमस्ति, किन्तु तदर्थम् अर्थवत् इति शब्दस्य अर्थवत् सूत्रे उपादानं न कर्तव्यम्। कथं? तर्हि अधातुः इत्यत्र लाघवात् पर्युदासः वर्तते। पर्युदासे सति धातु भिन्नः धातु सदृशः अयम् अर्थः लभ्यते। सादृश्यञ्च अर्थवत्वेन रूपेण ग्रहिष्यते, तथा च धातु भिन्नं धातु सदृशम् अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। अत्र अर्थवत् इति पदस्य उपादानाभावेपि धातु पर्युदासेन प्रत्यय पर्युदासेन च अर्थवत्वस्य लाभः संभवति। तेन पर्युदास लभ्य अर्थवत्वेनैव दश दाडिमानि षडपूपाः इति निरर्थक समुदायस्य प्रातिपदिक संज्ञायाः व्यावृत्तिः कर्तुं शक्यते। तदर्थं शब्दतः अर्थवत् इति पदस्य उपादानं सूत्रे नावश्यकम्। तदुपरि सिद्धान्ती वदति सत्यम्, यद्यपि अत्र धातु पर्युदासेन अर्थवत्वं लभ्यते, तथापि अर्थवत् इति सूत्रे अर्थवत् ग्रहणम् उत्तरार्थं वर्तते। कृत्तद्धित समासाश्च इत्यत्र अनुवृत्त्यर्थम् अर्थवत् इति पदं वर्तते। अर्थवत् इति पदस्य अत्र सूत्रे
अर्थवत् सूत्रे प्रयोजनं नास्ति अपितु उत्तरार्थं कृत्तद्धित समासाश्च इति सूत्रे अनुवृत्त्यर्थम अर्थवद इति पदम वर्तते। तर्हि पूर्व पक्षी कथयति यत् यदि कृत्तद्धित समासाश्च इत्यत्र अनुवृत्त्यर्थमेव अर्थवत् पदम आवश्यकं तर्हि कृत्तद्धित समासाश्च इत्यत्रैव अर्थवत् शब्दस्य पाठः अंगीकार्यः। अर्थवत् सूत्रे अर्थवत् शब्दस्य पाठः किमर्थं क्रियते? यतोहि अत्र प्रयोजनं नास्ति। तर्हि यत्र प्रयोजनं वर्तते तत्रैव अर्थवत् इति पदस्य पाठः कर्तव्यः इति एकः प्रश्नः। अथ च अर्थवत् पदस्य कृत्तद्धित समासाश्च इत्यत्र कीदृशं प्रयोजनं वर्तते? यस्य प्रयोजनस्य सिद्ध्यर्थम अर्थवत् इति पदं तत्र आवश्यकम् इति द्वितीयः प्रश्नः। प्रथम प्रश्नस्य समाधानं सिद्धान्ती वदति यत् अत्र कृत्तद्धित समासाश्च इति सूत्रे एव अर्थवत् ग्रहणस्य प्रयोजनमस्ति, किन्तु अत्र अर्थवत् सूत्रे अर्थवत् शब्दस्योपादानं हेत्रपो इति न्यायेन वर्तते। अधुना हेत्रपो इति न्यायः कः? तर्हि इकोचि विभक्तौ इति सूत्रे अचिक् ग्रहणम् उत्तरार्थं वर्तते। तत्र कथमस्ति प्रसंगः? इकोचि विभक्तौ इति सूत्रे अचिक् ग्रहणं मास्तु, केवलम् इकः विभक्तौ। तदानीं सूत्रस्य अर्थः स्यात् इगन्ताङ्गस्य क्लीवे विद्यमानस्य इगन्ताङ्गस्य नुम् स्यात् विभक्तौ। तथा च अजादि विभक्तौ एव नुमागमः इष्यते, हलादि विभक्तौ नुमागमः निष्यते बारिभ्याम् इत्यादौ। अधुना अचीति पदस्य उपादानाभावे हलादि विभक्तावपि नुमागमः प्रसज्येत, तद्व्यावृत्त्यर्थं सूत्रे अचिग्रहणं। तर्हि उच्यते तद्व्यावृत्त्यर्थमपि अचिग्रहणं नावश्यकं, यतोहि बारिभ्याम् इत्यादौ भ्याम् इति हलादि विभक्ति परतः नुमागमः विधीयताम्, तर्हि बारिन् भ्याम् इति स्यात्। एवञ्च स्वादिस्व सर्वनाम स्थानेषु इति सूत्रेण बारिन् इत्यस्य पदसंज्ञायां नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः भविष्यति। एवञ्च नुमागमे कृते अकृते वा रूपभेदः न वर्तते, अतः सूत्रे अचिग्रहणं नावश्यकम्। तर्हि पुनः आशंका भवति यत् संबुद्धौ नुमागमः स्यात्, तत्र नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः वक्तुं न शक्यते, यतोहि तत्र नङि संबुद्ध्योः इति सूत्रं वर्तते। ङि प्रत्यये परतः संबुद्धि प्रत्यये परतश्च नकारस्य लोपः न भवति। हे राजन्, तर्हि अत्रापि बारि शब्दात् संबोधने प्रथमायाः सुप्रत्यये कृते बारिसु इति स्थिते इदानीम् अचिग्रहणाभावे अत्र नुमागमः स्यात्। एवञ्च तस्य नलोपः प्रातिपदिकान्तस्य इति सूत्रेण लोपः कर्तुं न शक्यते। नङि संबुद्ध्योः इति सूत्रेण नलोपस्य निषेधात्, तथा च संबुद्धौ नकार श्रवणापत्ति रूपः दोषः स्यात्, तद्व्यावृत्त्यर्थम् अचीति पदस्योपादानं कर्तव्यम्। एवञ्च सुप्रत्ययः हलादि विभक्तिः वर्तते, अतः अजादि विभक्तित्वाभावात् नुमागमः न भविष्यति। तदुपरि उच्यते यत् अत्र
वारिसु इत्यवस्थायाम् इकोचि विभक्तौ इति सूत्रे अचिग्रहणाभावे नुमागमस्यापि प्राप्तिः अस्ति। एवञ्च समोर्नपुंसकात् इति सूत्रेण सुप्रत्ययस्य लुक् अपि प्राप्नोति। तथा च अत्र नुमागमः स्यात् लुक् वा स्यात् तर्हि लुक् नित्यविधिः वर्तते। नित्यत्वं नाम कृताकृत प्रसंगित्वं नित्यत्वं। तर्हि नुमागमे कृतेपि स्वमोर् नपुंसकात् इति सूत्रेण सु इत्यस्य लुक् प्राप्नोति। नुमागमा भावेपि समोर् नपुंसकात् इति सूत्रेण सु इत्यस्य लुक् प्राप्नोति। अतः नुमागमे कृते अकृते वा सोः लुक् प्राप्नोति। अतः कृताकृत प्रसंगित्वेन समोर् नपुंसकात् इति सूत्रेण विधीयमानः सोर्लुक् नित्यः। नुम् तु नित्यः न वर्तते, यतोहि लुकः अप्रवृत्ति दशायां नुमः प्राप्ति वर्तते। लुक् प्रवर्तनान लुक् प्रवृत्त्यनन्तरं तु नुमः न प्राप्तिः हलादि विभक्ति परकत्वाभावात्। अतः नुम् न नित्यः, तस्मात् नित्यत्वात् अत्र सुलोप एव भविष्यति। अत्र प्रत्यय लोपे प्रत्यय लक्षणम् इति सूत्रेण लुप्यमान प्रत्ययस्य स्थानिवद्भावः कर्तुं न शक्यते, यतोहि न लुमतांगस्य इति शास्त्रेण निषेधस्य। लुमता शब्देन लुप्ते प्रत्यये परतः तन्निमित्तकम् अंगकार्यं न स्यात्। इको ची विभक्तौ इति सूत्रेण इगन्तांगस्य नुमागमः विधीयते। अतः न लुमतांगस्य इति निषेधेन अत्र प्रत्यय लोपे प्रत्यय लक्षणम् इति शास्त्रेण लुप्यमान प्रत्ययस्य स्थानिवद्भावः न स्यात्। तथा च हलादि विभक्ति परकत्वाभावेन नुमागमस्य प्राप्तिरेव नास्ति। तस्मात् अचि इति पदं व्यर्थम्। तर्हि अचि इति पदं किमर्थम्? तर्हि उच्यते अचि इति पदम् उत्तरत्र अनुवृत्त्यर्थम्, अग्रिम सूत्रे अनुवृत्त्यर्थम्। तर्हि अग्रिम सूत्रे यदि अनुवृत्तिः अपेक्षिता अस्ति तर्हि तत्रैव अचि इत्यस्य ग्रहणं कर्तव्यम्। अत्र सूत्रे अचि इत्यस्य ग्रहणं किमर्थं क्रियते? तर्हि तत्रोक्तं यत् न लुमतांगस्य इति निषेधस्य अनित्यत्व ज्ञापनाय इकोचि विभक्तौ इति सूत्रे अचि ग्रहणं क्रियते। एवञ्च अचि ग्रहणेन न लुमतांगस्य इति प्रतिषेधः अनित्यः इति ज्ञाप्यते। तेन वारि शब्दात् त्रपु शब्दात् वा संबोधने प्रथमायाः सुप्रत्यये कृते नपुंसकाच्च इति सूत्रेण सुप्रत्ययस्य लुकी जाते। अधुना लुप्यमान प्रत्ययस्य स्थानिवद्भाव विधानार्थं प्रवृत्तस्य प्रत्यय लोपे प्रत्यय लक्षणम् इति सूत्रस्य प्रतिषेधः न लुमतांगस्य इति सूत्रेण न भवति, तस्य अनित्यत्व। तथा च लुप्यमान प्रत्ययस्य स्थानिवद्भावेन सत्वं जातम्। एवञ्च अत्र ह्रस्वस्य गुणः ह्रस्वान्तांगस्य गुणः स्यात् सम्बुद्धौ इत्यर्थकेन ह्रस्वस्य गुणः इति सूत्रेण गुणः भवति। तेन हेत्रपो। यदा तु नलुमतांगस्य इति शास्त्रेण प्रत्यय लोपे प्रत्यय लक्षणम् इत्यस्य निषेधः तदा हेत्रपु। एवञ्च नलुमतांगस्य इत्यस्य प्रतिषेधस्य अनित्यत्व ज्ञापनस्य फलं वर्तते हेत्रपो हेत्रपु इति प्रयोगद्वयस्य सिद्धि। सोऽयं हेत्रपु इति न्यायः। तर्हि अत्रापि अर्थवत् ग्रहणम् उत्तरार्थं वर्तते, तथापि हेत्रपो इति न्यायेन अर्थवत् शब्दस्य उपादानम् अर्थवत् सूत्रे एव कृतम्। तर्हि भवतां प्रश्नस्य यत् तत्र तु हेत्रपो
हेत्रपु इति उभयविध प्रयोगस्य सिद्धि प्रयोजनं वर्तते। यतो हि अचिग्रहणेन नलुंतांगस्य इत्यस्य निषेधः ज्ञापयिष्यते। तेन निषेधेन हेत्रपो इत्यत्र संबुद्धि निमित्तकः गुणः सिद्ध्यति। अत्र हेत्रपो इति न्यायेन अर्थवत् पदस्य पाठः अस्ति। तर्हि तेन अर्थवत् ग्रहणेन किं ज्ञाप्यते? यथा तत्र अचिग्रहणेन नलुंतांगस्य इति निषेधस्य अनित्यत्वं ज्ञापितं, तद्वत् अत्र अर्थवत् ग्रहणेन किं ज्ञापितं भविष्यति? तर्हि सिद्धान्ती कथयति नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्वम् अर्थवत् ग्रहणेन ज्ञापयिष्यते। यथा इकोचि विभक्तो इत्यत्र सावधानतया श्रोतव्यम्। ग्रंथेषु तु केवलं हेत्रपो इति न्यायेन अर्थवत् इत्यस्य ग्रहणम् अस्ति इत्येव प्रतिपादितं वर्तते। किन्तु तत्र इकोचि विभक्तौ इत्यत्र अचिग्रहणं नलुंतांगस्य इति प्रतिषेधस्य अनित्यत्व ज्ञापनाय वर्तते। तर्हि अत्र हेत्रपो इति न्यायेन अर्थवत् सूत्रे अर्थवत् शब्दस्य उपादानम् अस्ति। तर्हि अनेन अर्थवत् शब्दग्रहणेन कस्य अनित्यत्वं ज्ञाप्यते? तर्हि नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्वं ज्ञाप्यते। एवंच नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्व ज्ञापनार्थं अर्थवत् सूत्रे अर्थवत् शब्दस्य उपादानं कृतं वर्तते। यदि कृत्तद्धित समासाश्च इत्यत्रैव पाठः स्यात् तर्हि नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्व बोधकं किमपि पदम् अर्थवत् सूत्रे न स्यात्। एवंच तस्य न्यायस्य अनित्यत्वं न स्यात्। अतः हेत्रपो इति न्यायेन अर्थवत् शब्दस्य ग्रहणम् अर्थवत् सूत्रे वर्तते। इदानीं द्वितीयः प्रश्नः अवशिष्यते यत् कृत्तद्धित समासाश्च इति सूत्रे अर्थवत् पदस्य अनुवृत्तेः किं प्रयोजनम्? तर्हि उच्यते तदन्त विधिरेव प्रयोजनम्। कथम्? अत्र यदि अर्थवत् शब्दस्योपादानं न क्रियते तदा तदन्त विधिः न प्राप्नोति। कथं कृत्वा न तदन्त विधिः? तर्हि संज्ञा विधौ प्रत्यय ग्रहणे न तदन्त ग्रहणम्। संज्ञा विधौ प्रत्यय ग्रहणे तदन्त विधिः न भवति, तदन्त ग्रहणं न भवति। सुप्तिङन्तं पदम् इति सूत्र घटक अंत शब्द ग्रहणेन संज्ञा विधौ प्रत्यय ग्रहणे न तदन्त ग्रहणम् इति परिभाषा ज्ञाप्यते। तस्याः परिभाषायाः अर्थः साक्षात् प्रत्ययनिष्ठ उद्देश्यता निरूपित विधेयता वति यदि संज्ञा भवति तर्हि तत्र प्रत्ययः तदन्तस्य बोधको न भवति। साक्षात् प्रत्ययनिष्ठ उद्देश्यता निरूपित विधेयता प्रयोजकम् यत् संज्ञापदम् अथवा संज्ञानिष्ठ विधेयता निरूपित साक्षात् उद्देश्यता प्रयोजकम् यत् प्रत्यय पदम् तत्
तदन्तोपस्थापकं न भवति। तर्हि अत्र कृत्तद्धित समासाश्च अत्र प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित साक्षात् उद्देश्यता कृति तद्धिते च वर्तते। अतः अत्र प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यं सम उपस्थाप्य येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधिः कर्तुं न शक्यते। अतः कृत्तद्धित समासाश्च इति सूत्रे अंतग्रहणं कर्तव्यम्। तदा भाष्ये उक्तम् अंतग्रहणं न कर्तव्यम् अर्थवत् इत्यनुवर्तते। अर्थवत् इत्यनुवर्तते अतः अंतग्रहणं न कर्तव्यम्। अर्थवत् इत्यनुवर्तते अतः अंतग्रहणं न कर्तव्यम् इति वाक्यस्य कैयटाचार्यैः अर्थः कृतः अर्थवत् ग्रहणानुवृत्ति सामर्थ्यात् तदन्त विधिः। कः अभिप्रायः अस्य ग्रन्थस्य? तर्हि उच्यते अर्थवत् इति पदम् अनुवर्तते। अधुना कृत्तद्धित समासाश्च इति सूत्रे अर्थवत्वम् एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वम् अभिप्रेतम वर्तते। प्रशंसायां मतु प्रत्ययस्य स्वीकारात् एवंच एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वम् केवलं कृति तद्धिते वा न संभवति अपितु कृदन्ते तद्धितान्ते एव संभवति। यदि तदन्त विधि न स्यात् तर्हि कृति तद्धिते च लो एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपार्थवत्वस्य अभावात् अत्र अर्थवत्वस्य बाधादेव अर्थवत्वं कृति तद्धिते च विशेषणं न संभवति। तस्मात् अर्थवत् ग्रहणानुवृत्ति सामर्थ्यात् तदन्त विधि तथा च कृदन्त अर्थवत् तद्धितान्त अर्थवत् इति जातम्। इदानीं तदाद्यंसः इति उपस्थितं वर्तते। तत्र तदन्त विधौ जाते सति कृदन्त इत्यस्य तदादि इत्यनेन साकम् अभेदान्वयः। कृदन्त तदादि अर्थवत् तद्धितान्त तदादि अर्थवत् प्रातिपदिकं भवति। तदुक्तं भाष्ये कृत्तद्धितान्तौ कृत्तद्धितान्ता एव अर्थवन्तः न केवलं कृतस्तद्धिताः वा। कृदन्ते तद्धितान्ते च एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वं वर्तते। अतः कृदन्तं तद्धितान्तं च अर्थवत् न केवलाः कृतस्तद्धिता वा। केवलं कृत प्रत्ययः केवलं तद्धित प्रत्ययो वा अर्थवान् नास्ति। यतो हि उत्तर सूत्रे एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वम् अभिप्रेतम वर्तते। केवलस्य कृत प्रत्ययस्य केवलस्य तद्धित प्रत्ययस्य वा लोके प्रयोगार्हत्वमेव नास्ति। कांचित् प्रकृतिम् आनीय तस्याः प्रकृतेः लोपं विधाय तद्धित प्रत्ययस्य प्रयोगः कर्तुं शक्यते। यथा अधुना इदानीं तत्रापि प्रकृतिः अस्त्येव, केवलस्य तद्धित प्रत्ययस्य न प्रयोगः। पूर्वं यतो हि प्रक्रिया ज्ञानवतां प्रकृतिरपि अत्र प्रयुक्ता आसीत् इति ज्ञानं तु भवत्येव। अतः अधुना इदानीम् इत्यादौ केवलस्य प्रत्ययस्य न प्रयोगः अपितु सप्रकृतेः प्रत्ययस्यैव प्रयोगः। एवंच तदन्त विधि संपादनाय
कृत्तद्धित समासाश्च इति सूत्रे अर्थवत् इति पदम आवश्यकम। उत्तर सूत्रे आवश्यकस्यापि अर्थवत् शब्दस्य हेत्रपो इति न्यायेन अत्र पूर्व सूत्रे पाठः कृतः वर्तते इति सिद्धान्तिना उच्यते। तदनन्तरं सिद्धान्तिनां पक्षतः पूर्वपक्षीणाम् उपरि कश्चन मध्यस्थः प्रश्नं करोति, तस्य सिद्धान्तिना एव खण्डनं करिष्यते। यतो हि मध्यस्थेन यं प्रश्नं करोति स प्रश्नः सिद्धान्तिनां युक्तियुक्तः न प्रतिभाति। कीदृशः प्रश्नः? तर्हि पूर्वपक्षिणा उक्तमासीत् यत् धातुपर्युदासेनैव अर्थवत्वस्य लाभः सम्भवति, तेनैव दश दाढिमानि षडपूपाः इति निरर्थक समुदायस्य व्यावृत्तिः कर्तुं शक्यते। तदर्थं सूत्रे अर्थवत् इति पदस्य उपादानं नावश्यकम्। तदुपरि कश्चन मध्यस्थः पूर्वपक्षिणाम् उपरि शङ्कां करोति यत् धातुपर्युदासः प्रत्ययपर्युदासो वा अर्थवत्वं न गमयति। कथं? यत्र सादृश्यं गृह्यते तत्र कश्चन नियमः भवति। कः नियमः? तर्हि यत्र सादृश्यं गृह्यते तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मेणैव सादृश्यं गृह्यते इति नियमः। सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मेणैव सादृश्यं गृह्यते स च धर्मः अनियोगी वृत्तिरपि स्यात्। केवलं सादृश्य प्रतियोगितावच्छेदकः सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतः धर्मः भवति, किन्तु सधर्मः यदि अनियोगी वृत्ति न भवति तर्हि तेन धर्मेण सादृश्यं नेतुं न शक्यते। यथा भवद्भिः पठितं स्यात् भूवादयो धातवः भूप्रभृतयो वा सदृशाः क्रियावाचकाः धातुसंज्ञकाः भवन्ति। तर्हि एकस्मिन् कल्पे वा सादृश्यं क्रियावाचकत्वेन रूपेण दीक्षितैः गृहीतम्। तर्हि अधुना वा सदृशाः इत्युक्ते सादृश्य प्रतियोगी भवति वा, सादृश्य प्रतियोगितावच्छेदको धर्मः वात्वं तद्व्यापकी भूतः धर्मः हलादित्वमपि भवितुमर्हति, किन्तु हलादित्वं सर्वाणि योगी वृत्ति न धर्मः। यतो हि एज्री कंपने एध वृद्धौ ईश इच्छायां अजादेरपि धातु संज्ञा अभिप्रेता वर्तते। तर्हि हलादित्वं यद्यपि सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतः धर्मः, किन्तु स सर्वाणि योगी वृत्ति न भवति इति कृत्वा हलादित्वेन आदन्तत्वेन अजन्तत्वेन वा सादृश्यं न गृहीतम्, अपितु क्रियावाचकत्वेनैव रूपेण सादृश्यं गृहीतम्। क्रियावाचकत्वञ्च भूप्रभृति सर्वाणि योगी वृत्ति धर्मः इति कृत्वा क्रियावाचकत्वं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतं सदपि अनियोगी वृत्ति भवति इति कृत्वा क्रियावाचकत्वेनैव रूपेण सादृश्यं गृहीतम्। तर्हि यत्र सादृश्यं गृह्यते तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मेण सादृश्यं गृह्यते स च धर्मः अनियोगी वृत्तिरपि स्यात्। तर्हि अत्र धातु सादृश्यं गृहीतं शब्दस्वरूपे। तर्हि धातु सादृश्यं केन रूपेण? तर्हि पूर्वपक्षिणा उक्तम् अर्थवत्वेन। तर्हि यः मध्यस्थः वर्तते स वदति यत् अर्थवत्वं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मः न वर्तते। कथम? अधुना सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मः कदा स्यात्?
यदा यत्र यत्र धातुत्वं तत्र तत्र अर्थवत्वं। यतो हि धातु सादृश्यं गृह्यते तर्हि सादृश्यस्य प्रतियोगी भवति धातु, प्रतियोगितावच्छेदको धर्मः धातुत्वं, तद व्यापकी भूतो धर्मः अर्थवत्वम् इति वक्तव्यम्। किंतु अर्थवत्वं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतो धर्मः न भवति। कदा स्यात् यत्र यत्र धातुत्वं तत्र तत्र अर्थवत्वम्। एवमेव प्रत्यय भिन्न इत्यस्य अप्रत्यय इत्यस्य प्रत्यय भिन्नः प्रत्यय सदृशः, तथा च सादृश्य प्रतियोगी प्रत्ययः प्रतियोगितावच्छेदको धर्मः प्रत्ययत्वं, तद व्यापकी भूतः धर्मः अर्थवत्वं न भवति। अत्रापि प्रत्ययत्व व्यापकम् अर्थवत्वम् अस्ति, तर्हि यत्र यत्र प्रत्ययत्वं तत्र तत्र अर्थवत्वम् इति वक्तव्यम्। तन्न संभवति। कथं? यतो हि अधीते इत्यत्र इङ् इत्यत्र धातुत्वम् अस्ति, किन्तु अर्थवत्वं न वर्तते। अधिपूर्वस्यैव इङः अर्थबोधकत्वात्। एवञ्च धातुत्वम् अधीते इत्यत्र अध्युपसर्गरहिते इङि अपि धातुत्वम् अस्ति, तत्र अर्थवत्वं न वर्तते। अतः अर्थवत्वं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूतः धर्मः न जातः। यतो हि धातुत्वाधिकरण वृत्ति अभाव प्रतियोगी एव अर्थवत्वं जातम्। अर्थवत्वं कदा धातुत्व व्यापकं स्यात्? यदा धातुत्वाधिकरण वृत्ति अभाव अप्रतियोगी अर्थवत्वं स्यात्, तदा तु वक्तुं शक्यते यत् अर्थवत्वं धातुत्व व्यापकं। किन्तु तथा न भवति। यतो हि धातुत्वाधिकरणम् इङ् तद्वृत्ति अभावः अर्थवत्वं नास्ति। उपसर्गाणां द्योतकत्वपक्षः इति स्वीक्रियते चेत् तदानीम् उपसर्गाणां द्योतकत्वपक्षः इति स्वीक्रियते चेत् तदानीम् इङ् धातोरपि अर्थवत्वं सिद्ध्यति। तद् वक्ष्यामि। अधुना तस्य समाधानं सिद्धान्तिना उच्यते यत् अधुना पूर्व यः मध्यस्थः अस्ति सः कथं व्यभिचारं दर्शयति यत् धातुत्वम् अस्ति इङि, किन्तु तत्र अर्थवत्वं नास्ति। तर्हि अधुना वदतो व्याघातः। धातुत्वं नाम क्रियावाचकत्वं, तर्हि क्रियावाचकत्वम् अस्ति अर्थवत्वं नास्ति इति वदतो व्याघातः। कश्चन वदति, कथयति मम मुखे जिह्वा नास्ति, तदर्थं द्योतकत्व वाचकत्व विचारः न अपेक्षते। धातुत्वम् अस्ति चेत् अर्थवत्वम् आगतमेव। यतो हि धातुत्वं नाम क्रियावाचकत्वं। क्रियावाचकत्वम् अधुना यः शङ्कां करोति सः अपि स्वीकरोत्येव इति तस्य समाधानम् अग्रे केवलं तस्य कः आशयः इति आशयं प्रकटयामि। तर्हि अत्र इङ् उपसर्गरहिते इङि धातुत्वम् अस्ति, किन्तु तत्र अर्थवत्वं न वर्तते। अधुना भवद्भिः वक्तुं शक्यते यत् कीदृशं यः आशङ्कां करोति तस्य नये कीदृशम् अर्थवत्वम् अस्ति। तर्हि मम एवं प्रतिभाति, स चिन्तयति स्वातन्त्र्येण प्रयोगारहत्वरूपम् अर्थवत्वम्। स्वातन्त्र्येण प्रयोगारहत्वरूपम् अर्थवत्वम्। तर्हि इङः स्वातन्त्र्येण प्रयोगारहत्वं न वर्तते। सर्वदा अध्युपसर्गपूर्वक इङ इत्यस्य प्रयोगः भवति। कदाचित् अधि उपसर्गं विहाय इङ् इत्यस्य प्रयोगः न भवति। अतः स्वातन्त्र्येण प्रयोगारहत्वरूपम् अर्थवत्वं शङ्कितुः अभिप्रेतं वर्तते। तादृशम् अर्थवत्वं नास्ति। अतः व्यभिचारः। एवमेव यावकः इत्यत्र स्वार्थिके कन् प्रत्यये प्रत्ययत्वम् अस्ति, किन्तु तत्र अर्थवत्वं नास्ति, स निरर्थकः इति कृत्वा प्रत्ययत्वाधिकरण वृत्ति अभाव
प्रतियोगी एव अर्थवत्वं जातम्, अप्रतियोगी न जातम्, अतः प्रत्ययत्व व्यापकत्वमपि अर्थवत्वे वक्तुं न शक्यते। तस्मात् अर्थवत्वेन रूपेण सादृश्यं नेतुं न शक्यते। अतः दश दाडिमानि षडपूपाः इति निरर्थक समुदायस्य प्रातिपदिक संज्ञा व्यावृत्त्यर्थम् अर्थवत् इति पदस्य शब्दतः उपादानम् अर्थवत् सूत्रे कृतं वर्तते इति सिद्धान्तीनां पक्षतः कश्चन मध्यस्थः बिचमनिया यह मध्ये उपविश्य शास्त्रार्थं शृणोति स्म, स सिद्धान्तीनां पक्षतः समाधानं ददाति। तदा पूर्वपक्षी पृच्छति मध्यस्थं यत् भवद्भिः उच्यते धातुत्वम् अस्ति क्रियावाचकत्वं न धातुत्वम् अस्ति अर्थवत्वं नास्ति, तर्हि इङ् अध्ययने इति अर्थनिर्देशासङ्गतिः स्यात्। धातुपाठे तु इङ् अध्ययने इङः एव अर्थः निर्दिष्टः वर्तते। इदानीं भवद्भिः उच्यते अर्थवत्वं नास्ति, तर्हि इङ् अध्ययने इति अर्थनिर्देशस्य असङ्गतिः स्यात्। तदानीं मध्यस्थः वदति यत् अधि इ इत्यत्र यद् अर्थवत्वम् अध्ययन रूपार्थ रूपम अर्थवत्वं तत् इङि आरोप्य इङ् अध्ययने इति निर्देशः तत्र कृतः वर्तते। अर्थात समुदाय वृत्ति अर्थवत्वम् इङि आरोप्य इङ् अध्ययने इति निर्देशः कृतः वर्तते। अतः अधुना इङः निरर्थकत्वेपि इङ् अध्ययने इति निर्देशस्य अनुपपत्तिः न वर्तते। तस्मात् धातु पर्युदासः प्रत्यय पर्युदासो वा अर्थवत्वं न गमयति। अतः दश दाडिमानि षडपूपाः इति निरर्थक समुदायस्य प्रातिपदिक संज्ञायाः व्यावृत्त्यर्थम् अर्थवत् इति शब्दस्य शब्दतः उपादानम् अर्थवत् सूत्रे कृतं वर्तते। तदुपरि सिद्धान्ती वक्ष्यति यत् मम पक्षतः भवद्भिः यत् समाधानं प्रदत्तं तत् समाधानं न उचितम्। इदं प्रकरणं सुदूरं गमिष्यति, अतः श्वः भवतु, अद्य समापयितुं न शक्यते। इतः परं छात्राणां यदि जिज्ञासा अस्ति तर्हि कृपया वदन्तु। यतोहि कालः समाप्तः वर्तते, प्रायः 2 निमेषौ अवशिष्टौ स्तः। अतः प्रायः अद्य इदं प्रकरणं न समापयितुं शक्यते। अस्ति किंचित प्रष्टव्यम्? उत्तम जी, उत्तम जी, न श्रूयते? महोदय, धातुपदस्य तत्र यदि धात्वावयवलक्षण प्रत्ययपदस्य च प्रत्ययावयवलक्षण तस्मिन् पक्षे नाम प्रत्ययस्य नियमेन नाम तदानीं नियमेन धातोः कृत्यधितग्रहण नियमेन धातोः किञ्च प्रत्ययस्य प्रातिपदिकत्वं पार्यते। तत्र नियमस्वरूपं किमस्ति? तत्र नाम तद्धितपक्षे नियमस्वरूपं किमस्ति? धातोः प्रातिपदिक संज्ञा स्यात् तर्हि कृदन्तस्यैव, प्रत्ययान्तस्य प्रातिपदिक संज्ञा स्यात् तर्हि तद्धितान्तस्यैव। तेन प्रत्ययस्य पालनं कथं जातम्? अधुना प्रत्ययस्य प्रातिपदिक संज्ञायाः
वस्तुतः प्रत्ययः एवं वदति तस्य तन्नये प्रत्यय पर्युदासः नैव अपेक्षते। प्रत्यय पर्युदासः नैव अस्ति। प्रत्ययस्य अर्थवत् इति पदस्योपादानाभावेपि प्रत्ययस्य प्रातिपदिकसंज्ञायाः प्राप्तिः न भवति। कथं न भवति इति अनुपदमेव वक्ष्यामि। कदाचित् भवद्भिः पठितं स्यात्, तदर्थं वदामि। यतोहि तन्नये अर्थवत्वम् एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपम् अर्थवत्वं विवक्षितम्। एवञ्च प्रत्यये प्रत्ययावयवे वा एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपम् अर्थवत्वमेव नास्ति। अवगतम्? अतएव शेखरे भवद्भिः पठितं स्यात् यत् तदा प्रत्यय पर्युदासः विफल एव। आम्, तत् अस्ति तत्र। तर्हि इदानीं श्वः परश्वः वा अयं कल्पः आगमिष्यति, तत्र विस्तरेण निवेदयिष्यामः। अस्तु महोदय। अस्मिन् कल्पे प्रत्यय पर्युदासः न अपेक्षते। ज्ञातं महोदय। अन्येषाम् अस्ति प्रश्नः? नूतनाः छात्राः कृपया पृच्छन्तु। नूतनानां छात्राणां बोधार्थमेव अहं सरलया भाषया प्रतिपादयामि। भवन्तः अपि स्वोत्साहं पृच्छन्तु। भीतिः न कर्तव्या। ये नूतनाः वर्तन्ते, प्रथमवर्षीयाः द्वितीयवर्षीयाः, तेपि पृच्छन्तु। तर्हि अत्रैव समापयामि। आदिशिवसमारम्भां शङ्कराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्परां। स्वकीयां वाक्पुष्पाञ्जलिं पूज्यानां गुरुचरणानां पादपद्मयोः विनिवेद्य अत्रैव विरमामि। सर्वान् विदुषश्च प्रणमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते